श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं द्वितीयः सर्गः। रामलक्ष्मणौ पश्यन् सुग्रीवस्तयोर् वालिप्रेषितत्व मोहमानः स्वामात्यैः समं निलीनस्तस्तौ तत्र हनुमानस्तं युक्त्या समाश्वासयन् याते रामलक्ष्मणायोर्भावं जिज्ञासुः सुग्रीवो हनुमन्तं तत्र प्रैषयत्। तौ तु दृष्ट्वा महात्मानौ भ्रातरौ रामलक्ष्मणौ वरायुधधरौ वीरौ सुग्रीवशङ्कितौ भवत् उद्विग्नहृदयः सर्वा दिश समवलोकयन् न व्यतिष्ठत कस्मिंश्चित् देशे वा नरपुङ्गवः नैव चक्रे मनस्तातुं वीक्ष्यमानौ महाबलौ कपेः परमभीतस्य चित्तं व्यससादः व्यवससादः कपेः परमभीतस्य चित्तं व्यवससादः चिन्तयित्वा स धर्मात्मा विमृश्य गुरुलाघवं सुग्रीवः परमोद्विग्नः सवस्तैर्वानरैः सह ततः सचिवेभ्यस्तु सुग्रीवः प्लवगाधिपः शशंस परमोद्विग्नः पश्यंस्तौ रामलक्ष्मणौ एतौ वनस्मितं दुर्गं वालिप्रणिहितौ ध्रुवं छद्मना चिरवसनौ प्रचरन्ता विहागतौ ततः सुग्रीवसचिवा दृष्ट्वा परमधन्विनौ जग्मुर्गिरितटा तस्मात् अन्यच्छिखरमुत्तमं ते क्षिप्रमभिगम्यात यूतपर्षभम् हरयो वानरश्रेष्ठं परिवार्योपतस्थिरे एकमेकायनगताः प्लवमाना गिरेर्गिरिं प्रकम्पयन्तो वेगेन गिरीणां शिखराणि च ततः शाखा मृगा सर्वे प्लवमाना महाबलाः भभञ्जुश्चनगांस्तत्र पुष्पितान् दुर्गमाश्रितान् आप्लवन्तो हरिवराः सर्वतस्तं महागिरिं मृगमार्जारशार्दूलान् त्रासयन्तो ययुस्तदा ततः सुग्रीवसचिवाः पर्वतेन्द्रे समाहिताः सङ्गम्य कपिमुख्येन सर्वे प्राञ्जलय स्थिताः ततस्तु भयसन्त्रस्तं वालिकिल्बिषशङ्कितम् उवाच हनुमान् वाक्यं सुग्रीवं वाक्यकोविदः संभ्रम त्यज्यतामेष सर्वैर् वालि कृते महान् मलयोयं गिरिवरो भयं नेहास्ति वालिनः यस्मादुद्विग्नचेतास्त्वं विद्रुतो हरिपुङ्गव तं क्रूरदर्शनं क्रूर नेह पश्यामि वालिनं यस्मात् तव भयं सौम्यं पूर्वजात् पापकर्मणः सनेहवाली दुष्टात्मा न ते पश्याम्यहं भयम् अहो शाखा मृगत्वं ते व्यक्तमेव प्लवङ्गम लघुचित्ततयात्मानं न स्थापयसि मे यो मतौ बुद्धिविज्ञानसम्पन्नः जङ्गितैः सर्वमाचर न ह्य बुद्धिं गतो राजा सर्वभूतानि शास्तिः सुग्रीवस्तु शुभं वाक्यं श्रुत्वा सर्वं हनुमतः ततः शुभतरं वाक्यं हनुमन्तम् उवाचः दीर्घबाहु विशालाक्षौ शरचापासि धारिणौ कस्य न स्याद् भयं दृष्ट्वा ह्योतौ सुतोपमौ वालिप्रणिहितावेव शङ्केऽहं पुरुषोत्तमौ राजानो बहुमित्राश विश्वासो नात्र हि क्षमः अरयश्च मनुष्येण
विज्ञेयाच्छद्मचारिणः विश्वस्तान विश्वस्तान अभिविश्वस अभिवस्ताच्छि छिद्रेषु प्रहरन्त्यपि कृत्येषु वाली मेधावी राजानो बहुदर्शिनः भवन्ति परहन्तारस् ते ज्ञेया प्राकृतैर्निर नरैः तौ त्वया प्राकृतेनेव गत्वा ज्ञेयोऽप्लवङ्गम जङ्गितानां इङ्गितानां प्रकारैश्च रूपव्याभाषणेन च लक्षय स्वतयोर्भावं प्रहृष्टमनसौ यदि विश्वासयन् प्रशंसाभिरिङ्गितैश्च पुनः पुनः ममैवाभिमुखं स्थित्वा पृच्छत्वं हरिपुङ्गव प्रयोजनं प्रवेशस्य वनस्यास्य धनुर्धरौ शुद्धात्मानौ यदि स्वेतौ जानीहि त्वं प्लवङ्गम व्याभाषितैर्न वा रूपैर्वा विज्ञेया दुष्टतान्य दुष्टतानयोः इत्येवं कपिराजेन सन्दिष्टो मारुतात्मजः चकारगमने बुद्धिं यत्र तौ रामलक्ष्मणौ ततेति सम्पूज्य वचस्तु तस्य कपिसुभीतस्य दुरासदस्य महानुभावो हनुमान्ययौ तदा स यत्र रामोति बली स लक्ष्मणः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्वितीयः सर्गः।